वेदो नित्यमधीयताम् तदुदितम् कर्मस्वनुष्ठीयताम् तेनेशस्य विधीयतामपचितिः काम्ये मतिस्तृज्यताम् पापौ गः परिभूयताम् दोषोऽनुसन्धीयताम् आत्मेच्छ व्यवसीयतां निजगृहात् तूर्णं विनिर्गम्यताम् सङ्गस सुविधीयताम् भगवतो भक्तिर्दृढाधीयताम् शान्त्यादि परिचीयताम् दृढतरम् कर्मासु सुसन्त्यज्यताम् सद्विद्वानुप सर्वताम् प्रतिदिनम् तत्पादुके सेव्यताम् ब्रह्मैवक्षर मज्झताम् श्रुतिशिरो वाक्यं समाकर्ण्यताम् वाक्यार्धश्च विचार्यतां श्रुतिशिरः पक्षः समाश्रीयतां दुस्तर्कात्सु विरम्यतां श्रुतिमत तर्कोनुसन्धीयताम् ब्रह्मैवास्मि विभाव्यताम् आहारहर गर्वः परित्यज्यताम् देहे हम मतिरुज्यताम् बुधजनैर् वादः परित्यज्यताम् क्षुद्वादीश्च चिकिश्चताम् प्रतिदिनम् भिक्षौषधम् भुज्यताम् स्वाध्यन्नं न तु याच्यतां विधिवशात् प्राप्तेन सन्तुष्यताम् सीतोऽस्मादिविषह्यतां न तु वृथा वाक्यं समुच्छार्यताम् औदासीन्यमभीष्यतां जनकृपा ऐष्ठुर्यमृत्युच्यता एकान्ते सुखमास्यताम् परतरे चेतः समाधीयताम् पूर्णात्मा सुसमीक्षताम् जगदिदम् तद्बाधितम् दृश्यताम् प्राक्कर्म प्रविलाष्यताम् चितिबलाम् उत्तैर्हि शिष्यश्यताम् प्रारब्धम् तिह बुध्यताम् मधपरा ब्रह्मात्मना स्तीयता यस्लोकपञ्चकमिदम् पठते मनुष्यः सञ्चिन्तयन्त्यनुदिनं स्थिरतामुपेत्या प्राशन संस्कृति दवानलति प्रघोर तप प्र शांति चिति प्रभावात निति श्री शंकराचार्य विरचित साधन पञ्चकम् संपूर्णम्